इयं आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः निक्षितः शास्त्री। आदौ मुख्य वार्ताः। प्रधानमंत्री नरेन्द्र मोदी यूरोपीय आयोगस्य प्रमुखैः सह दूरभाष द्वारा वार्तालापं कृतवान्। केन्द्र सर्वकारेण अधुनावधि 45+16 कोटि कोवैक्सीन सूच्यौषधानि निःशुल्कं समुपलब्धानि कारितानि। महामारी संक्रमणस्य प्रकोपं वीक्ष्य पंजाब प्रशासनेन कतिपयाः रोधाः प्रवर्तिताः। देशे संक्रमणस्य द्वितीये प्रकोप मध्ये अद्य समागता किञ्चित् शान्तिदा सूचना समधिगता। विगते सप्ताहवधौ एकस्मिन्नेव दिने प्रायः 4,00,000 संख्याकानि प्रकरणानि पुष्टिंगतानि आसन्। देशे अधुनावधि 1,70,00,000+15 कोटि सूच्यौषधानि प्रदत्तानि। अपि च अद्य समायोक्ष्यमाणा आईपीएल क्रिकेट स्पर्धा निरस्ता। प्रियाः श्रोतारः, कोविड 19 संक्रमणे वृद्धिः पुनर्जायते। एतदर्थं निवेद्यते यत् असावधानतां मा व्यवहरन्तु। सममेव 45 वर्षतो वयोधिकैः सर्वैः जनैः सूच्यौषधं स्वीकरणीयम्। भवन्तः भवत्यश्च सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकृत्य सुरक्षिताः भवन्तु। मुखनासिकावरकं सन्धारयन्तु, दैहिकदौर्यं परिपालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु, औषधम् अपि समवधानतापि। अथ वार्ताः विशदीकृत्य। प्रधानमंत्री नरेन्द्र मोदी यूरोपीय आयोगस्य प्रमुखेन इरुसुल्ला वोन डेर लियनेन सह दूरभाष माध्यमेन वार्ताम् अकरोत्। तेन भारते यूरोपीय संघ देशेषु च कोविडस्य वर्तमान स्थितौ विचाराः प्रकटिताः। कोविड महामार्याः उपरि नियन्त्रणाय भारतस्य प्रयासेषु अपि प्रधानमन्त्रिणा चर्चा कृता। श्रीमान् मोदी भारतस्य सहायतायै यूरोपीय संघस्य तस्य देशानां च प्रशंसाम् अकरोत्। उभौ नेतारौ अस्मिन् सहमतिं प्रकटितवन्तौ यत् आगामि 8 दिनांके भावि सम्मेलनं उभयोः सम्बन्धानां दृढीकरणाय महत्वपूर्णो अवसरः भविष्यति। केन्द्र प्रशासनेन अधुना पर्यन्तं राज्येभ्यः केन्द्र प्रशासित प्रदेशेभ्यश्च 45+16 कोटितोऽधिकानि कोवैक्सीन सूच्यौषधानि निःशुल्कं समुपलब्धानि कारितानि। एतेषु 79+15 कोटिमितानां सूच्यौषधानां उपयोगः विहितः अस्ति। स्वास्थ्य परिवार कल्याण मंत्रालयेन निगदितं यत् अधुनापि राज्यानां केन्द्रशासित प्रदेशानां पार्श्वे 75,00,000 सूच्यौषधानि समुपलब्धानि सन्ति। मंत्रालयः समाश्वासयत् यत् आगामि 3 दिनैः एतेभ्यः 60,00,000 सूच्यौषधानि समुपलब्धानि कारयिष्यन्ते। स्वास्थ्य मंत्रालयः कोरोना संक्रमणात् सुरक्षायै सूच्यौषधीकरणम् एव महत्वपूर्णम् अस्ति इति उक्तवान्। देशे सूच्यौषधीकरणस्य तृतीयं चरणं प्रारब्धमस्ति। पंजाबे पूर्णरूपेण गमनागमने रोधादेशः नैव प्रवर्तयिष्यते, परं गृहविभागेन कतिपयाः अतिरिक्त प्रतिबन्धाः प्रवर्तिताः सन्ति। अत्रान्तरे केवलं आवश्यक वस्तूनां हट्टकानि उद्घटितानि स्थास्यन्ति। नात्यावश्यक वस्तूनां हट्टकानि अस्य मासस्य 15 दिनांकं यावत् पिनद्धानि भविष्यन्ति। प्रयोगशालासु चिकित्सा प्रतिष्ठानेषु च न कथमपि रोधादेशः प्रवर्तयिष्यते। आधिकारिकः प्रवक्ता समसूचयत् यद् विभिन्न यानैः समागच्छन्तः यात्रिणः कोरोना संक्रमिताः सन्ति चेत् राज्यं नैव प्रवेष्टुम् अर्हिष्यन्ति। कार्यालयेषु बैंकेषु च 50% कर्मिणः एव उपस्थास्यन्ते। चतुश्चक्रिकायां जनद्वयमेव अनुमतम् अस्ति। रोगवाहनानि आदेशात् विमुक्तानि सन्ति। विवाह समारोहेषु अन्तिमे संस्कारे वा 10+ जनाः न सम्मिलिताः भविष्यन्ति।
अत्रांतरे कृषक संघटनानि धर्मगुरवः साग्रहं विनिवेदितवन्तः यत्ते सभानाम् आयोजनं न कुर्वन्तु। सकलेषु राजनैतिक समारोहेषु समस्तेपि राज्ये पूर्णः प्रतिबन्धः भविष्यति। उक्तानाम् आदेशानाम् उल्लङ्घनकर्तृणः विरोधे आपदा प्रबन्धन अधिनियमस्य महामारी रोग अधिनियमस्य च अन्तर्गतं प्राथमिकी कार्यष्यते। देशे अधुनावधि 170,15,000,000,000 प्रदत्तानि सन्ति। स्वास्थ्य परिवार कल्याण मन्त्रालयः ज्ञापितवान् यत् ह्यः 10,000,000,000+ सूच्यौषधानि प्रदत्तानि। ओडिशायां कोरोना विषाणोः समेधमानं संक्रमणं ध्यात्वा प्रशासनेन 14-दिवसात्मकः प्रदेशव्यापी गमनागमन रोधस्य निर्णयः कृतः। रोधादेशः बुधवासरात् प्रारभ्य मई मासस्य 19-दिनांकपर्यन्तं प्रवर्तयिष्यते। प्रदेशे प्रतिदिवसात्मिका संक्रांत संख्या 10,000+ अधिका जायते। गमनागमन रोधावधौ खाद्यवस्तूनां क्रयणाय आपणानि प्रातः 6 द्वादशवादनपर्यन्तं उद्घाटयिष्यन्ते। संस्कृतवार्तायाः प्रसारणमिदं इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अपि च न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। देशे संक्रमणस्य द्वितीये प्रकोप मध्ये अद्य समागता किञ्चित् शान्तिदा सूचना समधिगता। विगते सप्ताहावधौ एकस्मिन्नेव दिने प्रायः 4,00,000 प्रकरणानि पुष्टिङ्गतानि आसन्। परम् अद्य संक्रमणसंख्यायाम् अपचितिः दृश्यते। तत्रैव अनुक्रमं द्वितीये दिने अद्य 3,00,000+ रोगिणः स्वस्थाः अभूवन्। अपरत्र नैकेषु राज्येषु महामार्याः सक्रिय प्रकरणेषु वृद्धिः जायते। देशे साम्प्रतं विषाणोः स्वस्थता प्रतिशतता 81.76% परिमिता अस्ति। स्वास्थ्य परिवार कल्याण विभागानुसारं अद्यावधि भूयोपि 260,00,000+ संक्रमण ग्रस्ताः जनाः आरोग्यं प्राप्तवन्तः। साम्प्रतं भारते 13,00,000+ रोगिणः उपचर्यमाणाः सन्ति। गते अहोरात्रे 17,00,400+ पीडिताः प्राणैः विमुक्ताः। अद्यावधि मृतकानां संख्या आहत्य प्रायः 18,00,000+ संजाता। अत्रांतरे भारतीय आयुर्विज्ञान अनुसंधान परिषद प्रत्यपादयत् यत् विगतासु 24 होरासु 15,00,000+ अधिकानां जनानां परीक्षणं संजातम्। अपरत्र गते अहोरात्रे 15,00,000+ कोरोना प्रारूप परीक्षणं विहितम्। एवम् आहत्य 16,00,029,00,000+ कोरोना प्रारूप परीक्षणं सम्पन्नम्। अद्य समायोक्ष्यमाणा आईपीएल क्रिकेट स्पर्धा निरस्ता। अहमदाबादे कोलकाता नाइट राइडर्स रॉयल चैलेंजर्स बेंगलुरु दलयोः मध्ये समायोक्ष्यमाणा प्रतियोगिता स्थगिता। कोलकाता नाइट राइडर्स दलस्य क्रीडकद्वयं संक्रमणग्रस्तं सूच्यते। इदं हि कारणं स्पर्धायाः स्थगनं निर्णीतम्। स्पर्धायाः नूतनतिथिः पश्चात् घोषयिष्यते। तावद्ध्येयं यत् गतदिने अहमदाबादे समायोजितायां स्पर्धायां दिल्ली कैपिटल्स दलेन पंजाब किंग्स दलं 7 क्रीडकानां हानि पुरस्सरं पराजितम्। अनेन जयेन सममेव दिल्ली कैपिटल्स दलं 12 मानांकं प्राप्य अंकतालिकायां शीर्षत्वं भजमानम् अस्ति। तत्रैव पंजाब किंग्स वृन्दं 6ष्ठे स्थाने वर्तते। ते मुख्यवार्ताः पुनरेकवारम्। प्रधानमन्त्री नरेन्द्र मोदी यूरोपीय आयोगस्य प्रमुखैः सह दूरभाषद्वारा वार्तालापं कृतवान्। केन्द्रसर्वकारेण अधुनावधि 45,00,000+ कोवैक्सीन सूच्यौषधानि निःशुल्कं समुपलब्धानि कारितानि। महामारी संक्रमणस्य प्रकोपं वीक्ष्य पंजाब प्रशासनेन कतिपयाः रोधाः प्रवर्तिताः, अपि च अद्य समायोक्ष्यमाणा आईपीएल क्रिकेट स्पर्धा निरस्ता इति।